श्रवस्तमम् ज्येष्ठराजम् ब्रह्मणा ब्रह्मणस्पतः शृण्वन्नोतिभिस्सीदसादनम् ॐ महागणपतये नमः गणपतिं त्वा त्वा गणपतिगुं हवामहे हवामहे गणपतिं त्वा त्वा गणपतिगुं हवामहे गणपतिगुं हवामहे हवामहे गणपतिं गणपतिगुं हवामहे कविं कविगुं हवामहे गणपतिं गणपतिगुं हवामहे कविं गणपतिमिति गणपतिं हवामहे कविं कविगुं हवामहे हवामहे कविं कवीनां कवीनां कविगुं हवामहे हवामहे कविं कवीनां कविं कवीनां कवीनां कविं कविं कवीनां उपमश्रवस्तममुपमश्रवस्तम कवीनां कविं कविं कवीनां उपमश्रवस्तमम् कवीनां उपमश्रवस्तममुपमश्रवस्तमम् कवीनां कवीनां उपमश्रवस्तमम् उपमश्रवस्तममित्युपमश्रवस्तमम् ज्येष्ठराजं ब्रह्मणां ब्रह्मणां ज्येष्ठराजं ज्येष्ठराजं ब्रह्मणा ब्रह्मणो ब्रह्मणो ब्रह्मणा ज्येष्ठराजं ज्येष्ठराजं ब्रह्मणां ब्रह्मणः ज्येष्ठराजमिति ज्येष्ठराजम् ब्रह्मणां ब्रह्मणो ब्रह्मणो ब्रह्मणा ब्रह्मणां ब्रह्मणस्पते पते ब्रह्मणो ब्रह्मणा ब्रह्मणां ब्रह्मणस्पते ब्रह्मणस्पते पते ब्रह्मणो ब्रह्मणस्पत आपते ब्रह्मणो ब्रह्मणस्पत आ पत आपते पत आनो न आपते पत आनः आनो न आन शृण्वन् शृण्वन् न आन शृण्वन् न शृण्वन् शृण्वन्नो न शृण्वन्नूतिभिः रूतिभिः शृण्वन्नो न शृण्वन्नूतिभिः शृण्वन्नूतिभिः रूतिभिः शृण्वन् शृण्वन्नूतिभिः सीदसीधोतिभिः शृण्वन् शृण्वन्नूतिभिः।